अस्य श्रीभौमस्तोत्रस्य भार्गव ऋषिः मंगलो देवता तृष्टुप्छन्दः ऋणापहरणे पाठे विनियोगः स्तोत्र मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरात्मजो महाकायः सर्वकामार्थसाधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिरो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहं स्तोत्रमंगारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमाशु विनाशयः ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गताः ऋणरोगादि दारिद्र्यं शत्रूणां च भयाततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्रीस्कन्दपुराणे भार्गव प्रोक्तं ऋणमोचकमङ्गलस्तोत्र।